संस्कृतनिबन्धः शीर्षिका भारतवर्षस्य विशेषता दुर्लभं भारते जन्म मानुष्यं तत्र सुदुर्लभम् अस्माकं देशः भारतवर्षमस्ति अयं सर्वेषां राष्ट्राणां श्रेष्ठतमः अस्ति अस्मिन् राष्ट्रे षड् ऋतवः सन्ति वसन्तर्तुः ग्रीष्मर्तुः वर्षर्तुः शरद् हेमन्तर्तुः शिशिरर्तुः च एते ऋतवः प्रतिवर्षं क्रमशः आयान्ति यान्ति च एतस्मात् कारणात् भारतवर्षम् अत्यन्तं शोभनीयम् अस्ति भारतवर्षस्य भौगोलिकी स्थितिः अतीवरमणीयमस्ति भारतवर्षस्य उत्तरस्यां दिशि हिमालयो नाम विशालः पर्वतः वर्तते अयं पर्वतः भारतजनन्याः किरीटमिव शोभते अस्मत्गिरेः भारतस्य महती रक्षा भवति अयं पर्वतः शत्रोः आक्रमणात् अस्मान् रक्षति शीतपवनादपि निवारयति च दक्षिणदिग्विभ विभागे हिन्दुमहासागरः भारतमातुः चरणौ प्रक्षालयति पूर्वादिग्विभागे पूर्वीयसागरः पश्चिमदिग्विभागे पश्चिमीयसागरः शोभेते भारतवर्षं कृषिप्रधानः देशः अस्ति अस्मिन् देशे कृषकाः आदिवसं क्षेत्रेषु महान्तं परिश्रमं कुर्वन्ति अयं भारतः नानाविधैः अन्नैः फलैश्च सम्पन्नः अस्ति अस्मिन् देशे बहवः निर्मलोदकाः नद्यः सन्ति गङ्गा यमुना सरस्वती ब्रह्मपुत्रश्च एताः नद्यः महत्यः शोभनाः सन्ति प्रान्ते प्रान्ते बहूनि वनानि उपवनानि च शोभन्ते भारतस्य काननेषु नानाप्रकारकाः जन्तवः पशवः पक्षिणश्च सन्ति अस्मिन् देशे बहूनि रमणीयानि नगराणि सन्ति प्रयागः वाराणसी दिल्ली कलिकता मुम्बै इत्याख्यानि नगराणि अतीवरमणीयानि सन्ति प्रयागे त्रिवेण्याः मनोहरं दृश्यं दर्शनीयमस्ति वाराणस्यां दशाश्वमेधतटे गङ्गायाः दर्शनं परमं शोभनमस्ति दिल्लीनगरे कुतुबमिनारः प्रसिद्धः अस्ति आगरानगरे ताजमहलाख्यं भवनञ्च अवलोकनीयमस्ति भारतनिवासिनः परिश्रमशीलाः सन्ति प्राचीनभारते सर्वे जनाः वर्णाश्रमधर्मानुसारिणः आसन् किन्तु वर्तमानभारते वर्णव्यवस्था न अवलोक्यते अस्माकं देशः धर्मप्राणः अस्ति भारते भगवान् श्रीरामचन्द्रः श्रीकृष्णश्च अवतरितौ आस्ताम् भगवतः रामचन्द्रस्य जन्मभूमिः अयोध्यानगरी अतीवरमणीया अस्ति भगवतः श्रीकृष्णस्य जन्मभूमिः मथुरानगरी महती शोभनीया अस्ति एवम् अस्मिन् भारते बहूनि तीर्थस्थानानि सन्ति तत्र तीर्थेषु नानाविधाः जनाः निवसन्ति सर्वेषां तीर्थस्थानानां पृथक् पृथक् महत्वं वर्तते बहवः यात्रिणः दूरतः एतानि तीर्थस्थानानि आगत्य महत्त्वपूर्णानि स्थानानि अवलोक्य महान्ति सुखानि अनुभवन्ति प्राचीनभारते संस्कृतभाषायाः महान्तः विद्वांसः आसन् संस्कृतम् अध्येतुम् इङ्ग्लेण्ड् जर्मन् रूस् अमेरिका आफ्रिका आस्ट्रेलिया इत्यादीनां राष्ट्राणां बहवः विद्वांसः भारतीयसंस्कृतिविषयशोधनकार्यं कृते आगच्छन् अपरराष्ट्रनिवासिनः भारतदेशस्य महतीं प्रशंसां कुर्वन्ति कश्मीरदेशः स्वर्गैव प्रतिभाति नैनीताल् शिम्ला हरिद्वारः दार्जिलिङ्ग् इत्यादीनां रमणीयनगराणां प्राकृतिकं सौन्दर्यं कस्य मनो न हरति उक्तञ्च भारतवर्षस्य महत्त्वं केनचित् कविना मनोहराणि स्थानानि रम्याण्युपनवनानि च नद्यश्च शोभनायत्र धन्येयं भारतावनिः ॐ शान्तिः शान्तिः शान्तिः